शैलेशदयापात्रन्धी भक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। द्वितीयाध्याये प्रथमः पादः तत्र तृतीयम् अधिकरणं तस्य द्वितीयः वर्गः अनुवर्तनभागः। अथोच्यते श्रुत्या जगतो ब्रह्मैककारणत्वे निश्चिते सति तत्कार्यस्यापि जगतः चैतन्य अनुवृत्तिः अभ्युपगम्यते यथा चेतनस्य सुषुप्तिमूर्च्छादिषु चैतन्य अनुपलम्भः तथा घटादिष्वपि सदैव चैतन्यम् अनुद्भूतम् अतएव चेतनाचेतन विभागः इति नैतदुपपद्यते। श्रुतिः ब्रह्मकारणत्वं वक्ति, अतः ब्रह्मैव कारणम्। जगत्तु चेतनाचेतनात्मकम्। चेतने जीवे तु चैतन्यं दृश्यते। अचेतनं यद्वर्तते तत्र चैतन्यस्य अनुवृत्तिः अस्ति, परन्तु अनुद्भूतम् उद्भूतं नास्ति। कार्यं जगत् तस्य अनुवृत्ति चैतन्य अनुवृत्तिः अभ्युपगम्यते। कथम् इति चेत् चेतनः जीवः एव सुषुप्तिं गच्छति, मूर्च्छां गच्छति, तथापि तत्र चैतन्य अनुवृत्तिः अस्ति एव। चैतन्यं नास्ति इति नोच्यते। यद्यपि चेतनः जीवः तथापि यदा मूर्च्छां गच्छति, मूर्च्छावस्थां प्राप्नोति, सुषुप्त्यवस्थां प्राप्नोति, तदानीं तत्र ज्ञानं न प्रकाशते चेदपि चैतन्यस्य अनुवृत्तिः अस्ति इति अभ्युपगम्यते। तद्वत् अचेतनेष्वपि एतेषु पदार्थेषु चैतन्यस्य अनुवृत्तिः अस्ति इति स्वीक्रियताम्। तथा घटादिष्वपि सदैव चैतन्यम् अस्ति, चैतन्यं परन्तु अनुद्भूतरूपेण वर्तते इति किमर्थं नाभ्युपगन्तव्यम्? अत एव चेतनाचेतनविभागः। अनुद्भूतचेतनः अचेतनः, उद्भूतचैतन्यं यत्र वर्तते सः चेतनः इत्येवं रूपेणैव चेतनाचेतनविभागः। अतः जगदपि चेतनाचेतनात्मकमेव। अतः प्रकृतिरेव कारणम् इत्यपेक्षया श्रुत्युक्तब्रह्मकारणत्ववादः अङ्गीकर्तुं शक्यते खलु इति सिद्धान्तदृष्ट्या आक्षेपं कृत्वा यत् यदि अथ उच्यते इत्युच्यते चेत् एतत् न उपपद्यते, नैतदुपपद्यते। यतः नित्यानुपलब्धिः असद्भावमेव साधयति। पश्यतु, सुषुप्तिमूर्च्छादिषु चेतनः यो वर्तते तत्र चैतन्यस्य उपलब्धिर्नास्ति, परन्तु नित्यरूपेण चैतन्य अनुपलब्धिर्नास्ति। सुषुप्त्यवस्था अनन्तरं तस्मिन् जागृतावस्थायां चैतन्य उपलब्धिरस्ति, मूर्च्छावस्थायां चैतन्योपलब्धिर्नास्ति, अनुद्भूतरूपेण भवति। यदा मूर्च्छावस्थातः बहिरायाति, जागृतावस्थाम् अधिगच्छति, तदानीं पुनः चैतन्यस्य उपलब्धिर्भवति। अतः चेतने जीवे चैतन्यस्य नित्यानुपलब्धिर्नास्ति। घटादिषु अनुद्भूतमिति केवलं वक्तव्यं, परन्तु चैतन्यस्य नित्यरूपेणैव अनुपलब्धिः। नाम पूर्वमपि कदापि घटादिषु चैतन्योपलब्धिर्नाभूत्, इदानीमपि नास्ति, अनन्तरमपि कदापि अस्माभिः चैतन्यं घटादिषु नोपलब्धुं शक्यते। अतः नित्य अनुपलब्धिः अविद्यमानसमानमेव। अतः तत्र नित्य यदि स्यात् उपलभ्येत, नोपलब्धेः नास्ति। तदपि उपलब्धिः कदाचिदस्ति वा इति चेत् कदाचिदपि नास्ति, सर्वदा नास्ति। नित्यम् अनुपलब्धिः
अविद्यमानमेव साधयति। अतः स्पष्टयन्ति यत् नित्य अनुपलब्धिः असद्भावमेव साधयति। अत एव चैतन्यशक्तियोगोऽपि तेषु निरस्तः। अत एव तेषु घटादिषु चैतन्यशक्तियोगोऽपि निरस्तः। चैतन्यशक्तियोग एव नास्ति। चैतन्यशक्तियोगः एतेष्वेव आत्मसु एव। अत एव चैतन्यशक्तियोगादेव इमे आत्मानः जीवाः चेतनाः इत्युच्यन्ते। तेषु चैतन्यशक्तियोगोऽपि अत एव निरस्तः। नित्य असद्भावमेव साधयति इति कृत्वा तत्र चैतन्यशक्तियोगः निरस्तः एव। यस्य हि क्वचित् कदाचिदपि यत्कार्य अनुपलब्धिः तस्य तत्कार्यशक्तिं ब्रुवाणः वन्ध्यासुतसमितिषु जननीनां प्रजननशक्तिं ब्रूयात्। अत्र कदाचिदपि चैतन्यशक्तिः चैतन्यस्य उपलब्धिरेव नास्ति। कुत्र? घटादिषु। तदपि कदाचिदपि नास्ति। पूर्वमपि नासीत्, इदानीमपि नास्ति, अग्रेपि कदापि न उपलभ्यते। तर्हि असद्भावः एव खलु। यदि एवमपि हठात् भवन्तः घटादिषु चैतन्यशक्तिः अस्ति, तत् अनुद्भूतरूपेण वर्तते इत्येवं रूपेण साधयितुं प्रवृत्ताः भवन्ति, तर्हि किं स्यात् चेत् वन्ध्यासुतसमितिषु यदि तज्जनन्याः प्रजननशक्तिं यथा साधयति तथा भवति। वन्ध्यायाः सुतः, वन्ध्या एव यदि सुतः इति स्यात् वन्ध्या एव न भवितुमर्हति। वन्ध्यासुतानां समितिः, ते मिलित्वा जनन्याः प्रजननशक्तिं साधयन्ति। भवितुमर्हति वा? ते सुताः चेत् तर्हि ते सुताः वन्ध्यासुताः न भवेयुः। सुतत्वादेव हेतोः वन्ध्यात्वं निर्गच्छति। अतः वन्ध्यासुतसमितिषु तत्प्रजन कदाचिदपि यत्कार्य अनुपलब्धिः तस्य तत्कार्यशक्तिं ब्रुवाणः। कदाचिदपि कार्यस्य उपलब्धिरेव नास्ति। वन्ध्या सुतः इति प्रसक्तिरेव नास्ति। तर्हि वन्ध्यायाः प्रजननशक्तिं ब्रूते। तद्भवितुमर्हति वा? न भवितुमर्हति। अतः उपलब्धिरस्ति चेत् तत्कृते सः कार्यः इत्येवं रूपेण उक्त्वा तत्कार्यस्य कृते कारणरूपेण तस्मिन् शक्तिं सामर्थ्यं च उपपादयितुं शक्यते। उपलब्धिरेव नास्ति। नाम घटादीनां चैतन्यवत्वेन रूपेण उपलब्धिरेव नास्ति। तर्हि घटादीनां चैतन्यशक्तिवत्वेन रूपेण चैतन्यशक्तिः अस्ति, तदपि अनुद्भूतरूपेण वर्तते इत्येवं रूपेण उपपादनं योग्यमेव न भवति खलु। अतः कथमपि ब्रह्मकारणत्ववादः तत्र योग्य एव न भवति इति तात्पर्यं। किञ्च वेदान्तैः जगतः ब्रह्मोपादानता प्रतिपादननिश्चये सति घटादीनां चैतन्यशक्तेः चैतन्यस्य वा अनुद्भूतस्य सद्भावनिश्चयः तन्निश्चये सति वेदान्तैः जगतो ब्रह्मोपादानता प्रतिपादननिश्चयः इति इतरेतराश्रयत्वं विलक्षणयोर्हि कार्यकारणभावः प्रतिपादयितुमेव न शक्यते। पश्यतु, एवमपि न केवलं तावदेव, जगतः ब्रह्मोपादानता प्रतिपादननिश्चयः कार्यः। जगत्कृते ब्रह्म उपादानम् इति वक्तव्यम्।
यदि ब्रह्मोपादानता निश्चयो भवति तदानीमेव खलु घटादीनां कृतेपि ब्रह्म उपादानम् इति उपपादयितुं शक्यते। ब्रह्मोपादानत्वं निश्चितं भवति चेत् घटादिषु चैतन्यशक्तिः वर्तते इति वक्तुं शक्यते। चैतन्यशक्तिः अस्तीति निर्णयो भवति चेत् ब्रह्म जगत्कृते कारणम् इत्युपपादयितुं शक्यते। इदानीं किं पूर्वं भवितुमर्हति? परस्परमाश्रयं। यावत्पर्यन्तं ब्रह्मोपादानकारणत्ववादः निश्चितो न भवति तावत्पर्यन्तं घटादिषु चैतन्यशक्तिनिर्णयो न भवति। यावत्पर्यन्तं घटादिषु चैतन्यशक्तिनिर्णयः सद्भावनिश्चयः न भवति तावत्पर्यन्तं ब्रह्मकारणत्ववादः अपि निर्णीतो न भवति। अतः परस्पराश्रयोऽपि दोषः भवति। एतदाश्रित्यैव तन्निश्चितं भवति, तन्निर्णयमाश्रित्यैव एतत् ब्रह्मकारणत्वं निश्चितं भवति। अतः परस्पराश्रयोऽपि दोषः तत्र तदवक्ति। वेदान्तैः जगतः ब्रह्मोपादानता प्रतिपादन निश्चये सति घटादीनां चैतन्यशक्तिः, घटादिषु चैतन्यशक्तिः अपि अस्ति। कुतः? ब्रह्मकारणं, ब्रह्मणि चैतन्यमस्ति, अतः घटादिषु अपि चैतन्यं भवेत्। तच्चैतन्यम् अस्ति परन्तु नोपलभ्यते, नाम अनुपलब्धिः, नाम तत्र वर्तते परन्तु उपलब्धिर्नास्ति, नाम अनुद्भूतरूपेण वर्तते इति वक्तव्यम्। यावत्पर्यन्तं चैतन्यशक्तिः अनुद्भूतरूपेण तत्र वर्तते इति निर्णयो न भवति तावत्पर्यन्तं ब्रह्मकारणत्ववादः निश्चितो न भवति। किमर्थमिति चेत् ब्रह्म कारणमिति चेत् ब्रह्म तु चेतनं, चेतनं कारणं भवति चेत् कार्येपि चैतन्यशक्तिः भवेत्। तत्र कार्ये घटादिष्वपि चैतन्यशक्तिः अस्ति इति वक्तव्यम्। अस्ति इति वक्तव्यं चेत् उपलभ्यता, उपलब्धिर्नास्ति, न पूर्वं न इदानीं न अनन्तरमपि उपलभ्यते चैतन्यशक्तिः। अविद्यमानस्य अनुपलभ्यमानस्य शक्तेः तत्र अङ्गीकारो वा कथं वा कर्तुं शक्यते? यावत्पर्यन्तं चैतन्यशक्तिनिर्णयः न भवति तावत्पर्यन्तं ब्रह्मकारणत्ववादः निर्णीतो न भवति। यावत्पर्यन्तं ब्रह्मकारणत्ववादप्रतिपादनं निश्चितं न भवति तावत्पर्यन्तं घटादिषु चैतन्यशक्तिसद्भावनिर्णयः न भवति इति परस्पराश्रयोऽपि दोषः। अरे इतरेताश्रयत्वमपि विलक्षणयोर्हि कार्यकारणभावः अस्तु, कार्यकारणभावः अस्तु तयोः, तथापि इति चेत् तद्भवितुं नार्हति। विलक्षणयोः कार्यकारणभावः न भवति। जगत् अचेतनं, ब्रह्म तु चेतनं। चेतनस्य कारणत्वम् अचेतनस्य वक्तव्यं चेत् तत्रापि चेतनत्वं भवेत्, चैतन्यं भवेत्, अथवा कारणमपि अचेतनमेव भवेत्। समानयोः एव कार्यकारणभावः। मृदा एव घटः जायते, न तु तन्तुभ्यः घटः जायते। पटः तन्तुभ्यः एव जायते, मृदा तन्तुः न जायते। अतः तन्तुत्वं कार्पासत्वं समानो धर्मः, मृत्वं समानो धर्मः। अत एव मृदयं घटः इत्येवं रूपेणापि व्यवहारः लोके दृश्यते। अतः समानयोरेव कार्यकारणभावः, विलक्षणयोः कार्यकारणभावः सर्वथा भवितुं नार्हत्येव। अत्र ब्रह्मविलक्षणत्वादेव हेतोः जगतः ब्रह्मकारणत्वं न उपपादयितुं शक्यते, अपि तु प्रकृतिकारणत्वमेव वक्तव्यम्। प्रकृतेः अचेतनत्वात् अचेतनस्य अस्य कारणत्वं शक्यते एव। किं पुनः प्रकृतिविकारयोः सालक्षण्यम् अभिप्रेतं यदभावात् जगतो ब्रह्मोपादानता प्रतिपादन असम्भवं ब्रूषे, न तावत् सर्वधर्मसारूप्यं कार्यकारणभाव अनुपपत्तेः। न हि मृत्पिण्डकार्येषु घटशरावादिषु पिण्डत्वाद्यनुवृत्तिर्दृश्यते। अथ येन केनचित् धर्मेण सारूप्यं
तज्जगद्ब्रह्मणोरपि सत्तादिलक्षणं सम्भवति। पुनः अपि एकः आक्षेपः, प्रकृतिविकारयोः सालक्षण्यम् अभिप्रेतम्। प्रकृतिः एवञ्च तद्विकारः, प्रकृतिः कारणं, विकारः कार्यः, तयोः सालक्षण्यम् अभिप्रेतं, परन्तु सर्वथा सालक्षण्यं भवितव्यम् इति तु न नियमः। यदभावात् जगतः ब्रह्मोपादानता प्रतिपादन असम्भवं ब्रूष। इदानीं सालक्षण्यं नास्ति जगद्ब्रह्मणोः। ब्रह्म चेतनं, जगत् अचेतनमयम्, अतः सालक्षण्य अभावात् जगद्ब्रह्मणोः कारणत्वं न भवितुमर्हति इति वक्ति इति ब्रूषे। कीदृशं प्रकृतिविकारयोः सालक्षण्यम् अभिप्रेतं, न तावत् सर्वधर्मसारूप्यं, समानत्वं सर्वधर्मसमानत्वं नापेक्षितं प्रकृतिकार्ययोः, नाम कारणकार्ययोः सर्वधर्मसारूप्यं नापेक्षितम्। अन्यथा मृत्स्वरूपेणैव भवति, तदानीं विकारः एव न भवति। घटे मृद्भावः एव पिण्डभावः भवति चेत् सः घट एव न, यतोहि मृदवस्थायामपि पिण्डभावः एव आसीत्, तद्भावे एव भवति चेत् घटः कार्ये एव न। अतः सर्वधर्मसारूप्यं नापेक्षितं, सर्वथा सारूप्यं, न तावत् सर्वधर्मसारूप्यं कार्यकारणभाव अनुपपत्तेः। तदानीं कार्यम् इदं कारणमिदम् इत्येवं रूपेणैव न भवति। कारणं कार्यात् भिन्नमेव भवति, कारणात् कार्यमपि भिन्नमेव भवति। समानयोः इति वक्तुं शक्यते, परन्तु सर्वधर्मसमानः न, मृत्वेन समानः इत्येव खलु उच्यते। तद्वदत्रापि ब्रह्म एवञ्च जगत् अनयोः अपि सर्वधर्मसारूप्यं नापेक्षितं, किञ्चित् धर्मसारूप्यम् अपेक्षितं। ब्रह्मापि सत्, कारणभूतं ब्रह्मापि सद्वस्तु, कार्यभूतं जगदपि सद्वस्तु, सत्तात्वेन रूपेण सारूप्यं वर्तते। सारूप्यम् अपेक्षितं खलु, सारूप्यमस्ति। घटमृदादिष्वपि मृत्वेन रूपेण सारूप्यमस्ति, न तु पिण्डत्वेन रूपेण सारूप्यं। कारणे पिण्डत्वमस्ति, कार्ये घटत्वं वर्तते, शरावत्वं वर्तते, कुड्यत्वं वर्तते। सर्वधर्मसारूप्यं भवति चेत् सः कार्ये एव न। अतः सर्वधर्मसारूप्यं नापेक्षितं कार्यकारणयोः। ब्रह्मकारणं जगत्कार्यं, तयोः सत्तात्वेन रूपेण सारूप्यं वर्तते। यद्यपि चैतन्यरूपेण सारूप्यं नास्ति, तथापि सत्तात्वेन रूपेण सारूप्यं तु अस्ति खलु। अतः वदति यत्र यत् न हि मृत्पिण्डकार्येषु घटशरावादिषु पिण्डत्वादि अनुवृत्तिर्दृश्यते। पिण्डत्व अनुवृत्तिर्दृश्यते वा? मृत्पिण्डे पिण्डत्वमस्ति, तस्यैव अनुवृत्तिः घटेपि शरावेपि दृश्यते वा न? घटे शरावे च पिण्डत्वमेव अनुवर्तते चेत् सः घट एव न, शराव एव न। अथ येन केनचित् धर्मेण सारूप्यं न, येन केनचित् धर्मेण सारूप्यम् अपेक्षितं। किं धर्मेण? मृत्वेन रूपेण तदस्ति। एवमत्रापि अस्ति ब्रह्म जगतोः सत्तात्वेन रूपेण वदति। तत् जगद्ब्रह्मणोऽपि सत्तादिलक्षणं सम्भवति इत्येवं रूपेण पुनः सिद्धान्तिनां परस्तात् आक्षेपे सति उच्यते येन स्वभावेन कारणभूतं वस्तु वस्त्वन्तराद् व्यावृत्तं तस्य स्वभावस्य तत्कार्येऽप्यनुवृत्तिः कार्यस्य कारणसालक्षण्यम्। येन हि आकारेण मृदादिभ्यो हिरण्यं व्यावर्त्यते
तदाकार अनुवृत्तिः तत्कार्येषु कुण्डलादिषु दृश्यते। ब्रह्म च हेयप्रत्यनीक ज्ञानानन्दैश्वर्य स्वभावं जगच्च तत्प्रत्यनीकस्वभावमिति न तदुपादानम्। पश्यन्तु, कारणभूतं वस्तु यद्वर्तते तस्य यः स्वभावः अस्ति, कारणं भूतं वस्तु यदि यत्स्वभावात् इतरेभ्यः व्यावृत्तं तत्स्वभावस्य अनुवृत्तिः भवेत्। मृत्वेन रूपेण मृत् कारणभूतं वस्तु, मृत्वेन रूपेण कारणभूतं मृद्वस्तु यदि कार्पासादिभ्यः व्यावृत्तम्, अतः मृत्वस्य अनुवृत्तिः भवेत्। कुत्र? कार्ये, नाम घटादिषु अस्ति। सत्तात्वेन रूपेण कारणत्वस्य अनुवृत्तिरस्ति इति वक्तुं शक्यते। कस्य सत्तात्वं? ब्रह्मणि अपि सत्तात्वं, सत्ता अस्ति, एवञ्च कार्ये जगति अपि सत्ता अस्ति। अतः सत्तारूपधर्मस्य यद् अनुवृत्तिः इति वक्तुं शक्यते। परन्तु सत्तारूपधर्मेण ब्रह्मणः इतरेभ्यः व्यावृत्तिः नास्ति। सत्तारूपधर्मः ब्रह्मणि अपि अस्ति, जगति अपि वर्तते, चेतने अपि जीवे अपि अस्ति, अचेतनपदार्थेषु अपि वर्तते। सत्तात्वेन रूपेण एते सर्वेपि समानाः। सत्तात्वधर्मं पुरस्कृत्य ब्रह्म जगद्भिन्नम् इति वक्तुं न शक्यते। येन धर्मेण तत् ब्रह्म इतरेभ्यः भिन्नं भवति तस्य धर्मविशेषस्य अनुवृत्तिः भवेत् कार्ये। यथा मृत्वस्य अनुवृत्तिः भवति, यथा हिरण्यस्य अनुवृत्तिः आभरणादिषु भवति। हिरण्यधर्मो यो वर्तते सः धर्मः यो अस्ति तदाधारेणैव खलु हिरण्यत्वधर्मेणैव खलु अहिरण्येभ्यः यद् सामान्यपदार्थेभ्यः भेदः उच्यते। तस्य धर्मस्य अनुवृत्तिः भवेत् कार्ये। कस्मिन्? रुचकादिषु, आभरणादिषु तदस्ति। सत्तात्वेन अनुवृत्तिः अस्ति चेत् तदपि सत्ता, एतदपि सत्ता। सत्ताधर्मेण अनुवृत्तिः न वक्तुं शक्यते। परन्तु सत्ताधर्मः तस्य असाधारणधर्मो नास्ति। कस्य? हिरण्यस्य अथवा घटस्य, नापि च ब्रह्मतत्त्वस्य। ब्रह्मकारणं किं कृते? जगत्कृते। परन्तु ब्रह्म जगत्कृते कारणमिति चेत् जगति विद्यमानेभ्यः पदार्थेभ्यः ब्रह्म भिन्नम् इति वक्तुं विद्यमान असाधारणधर्मः कः तस्य? हे प्रत्यनीकत्वं, समस्तकल्याणगुणायिकतानत्वम्। हेय प्रत्यनीकत्वम्, आनन्दैकतानत्वं किम् अनुवर्तते तत्र? नास्ति। अनुवृत्तिर्नास्ति तस्य धर्मस्य। सः धर्मः यदि कार्ये दृश्यते तर्हि वक्तुं शक्यते असाधारणधर्मानुवृत्तिः इति। अत्र तु असाधारणधर्मानुवृत्तिर्नास्ति। मृत्वस्य असाधारणधर्मस्य अनुवृत्तिरस्ति। हिरण्यस्य, हिरण्यगतस्य, हिरण्यत्वस्य, सुवर्णत्वस्य असाधारणधर्मस्य अनुवृत्तिः रुचकादिषु वर्तते। तथा चैतन्यरूपस्य तस्य अनुवृत्तिः अथवा तस्य हेयप्रत्यनीकत्वकल्याणगुणैकतानत्वम् इत्येवं रूपेण असाधारणधर्मरूपेण यद्भवद्भिरुच्यते वेदान्तिभिः, इदं परं ब्रह्म समस्त हेयप्रत्यनीकं कल्याणगुणैकतानम्। अत एव सर्वेभ्यः इतरेभ्यः चेतनेभ्यः जीवेभ्यः अपि इदं भिन्नम् ईश्वरतत्त्वम्। अचेतनेभ्यः अपि इदं
ब्रह्मतत्त्वं भिन्नं कुतः हेयप्रत्यनीकत्वात् इति खलु उच्यते। तस्य धर्मस्य अनुवृत्तिः भवेत् कार्ये, तदानीमेव तत् तस्य कार्यम् इति भवितुमर्हति। तद्वक्ति पश्यतु। अतः यच्च ब्रह्मज हेयप्रत्यनीक आनन्दैश्वर्य स्वभावं तस्य अनुवृत्तिरस्ति वा जगति? नास्ति। अपि तु विरुद्धमस्ति जगति। किमस्ति? हेयगुणसहितत्वं वर्तते, कल्याणगुणराहित्यं वर्तते। अतः जगच्च तत्प्रत्यनीकस्वभावं, तत्प्रत्यनीकं नाम प्रत्यनीकशब्दस्य विरुद्धः इति। तद्विरुद्धस्वभावं नाम ब्रह्मविरुद्धस्वभावं नाम कल्याणैकतानत्व हेयप्रत्यनीकत्व विरुद्धस्वभावं। कल्याणगुणाः तत्र न सन्ति, एवञ्च हेयगुणराहित्यमपि नास्ति, नाम हेयगुणसाहित्यमेव वर्तते। अतः तत् न उपादानं भवितुमर्हति। किम् उपादानं भवितुं नार्हति? ब्रह्म उपादानं भवितुं नार्हति। न च पुनः व्याख्या न च वैलक्षण्येऽपि कार्यकारणभावो दृश्यते। यथा चेतनात् पुरुषात् अचेतनानि केशाः केश नख दंत लोमानि जायन्ते, यथा च अचेतनात् गोमयात् चेतनो वृश्चिको जायते, चेतनाच्च ऊर्णनाभेः अचेतनस्तन्तुः जायते। नैतदेवं यतः तत्रापि अचेतनांशे एव कार्यकारणभावः। वैलक्षण्यम् अस्ति चेदपि कार्यकारणभावो दृश्यते। विलक्षणयोः कार्यकारणभावः नास्ति इति तु नास्ति। लोके पश्यन्तु, चेतनः पुरुषः, तस्मात् चेतनात् पुरुषात् नख केश इत्यादीनाम् उपजनिरस्ति वा न वा? नखानां कर्तने किं वेदना भवति? न भवति। केशकर्तने भवति वा? नखकर्तने कदाचित् चर्मस्पर्शादिकं भवति चेत् वेदना भवति। केशकर्तने तु न भवत्येव सर्वथा। मूलात् उत्पाटनं क्रियते तथापि तत्र न भवत्येव। छुरिकया क्रियते खलु। अतः चेतनात् अचेतनस्य उत्पत्तिः। नखादीनां नख दंत दन्तानामपि एवमेव। दन्तोपि अचेतने एव। तस्य उत्पत्तिरस्ति, वृद्धिरपि वर्तते। एवं अचेतनात् गोमयात् चेतनो वृश्चिको जायते। गोमयवृश्चिकन्यायः इत्येव उच्यते। गोमयः बहुदिनपर्यन्तं तत्र स्थाप्यते चेत् तन्निष्कास्यते चेत् तत्र वृश्चिकः समागतः भवति। गोमयात् वृश्चिकोपजनिः। गोमयः तु मलरूपेण विद्यमानं तत्, तस्मिन् तत्तु अचेतनमेव। तस्मात् चेतनस्य उत्पत्तिर्भवति खलु। अचेतन मलिनवस्तुभ्यः चेतनानां मशकादीनाम् उत्पत्तिरपि अस्ति। मस्किटोस् एतेषाम् उपजनिः भवति तत्र तत्र। चेतनेभ्यः भवति वा? अचेतनवस्तुभ्यः एव भवति। अत एव वदन्ति गृहे कुत्रापि मालिन्यं न भवेत्, मालिन्ये सति मशकादीनां सम्भवः इति खलु उच्यते। तद्भवत्येव खलु। अचेतनात् चेतनोत्पत्तिरस्ति। अचेतनात् चेतनोत्पत्तिरपि अस्ति इति भवति चेत् चेतनात् अचेतनोत्पत्तिः न भवति इति वक्तुं शक्यते वा? भवेदेव खलु। चेतनाच्च ऊर्णनाभेः अचेतनः तन्तुः जायते। चेतनः ऊर्णनाभिः, स्पैडर्, तस्मात् तन्तुः जायते। तन्तुभ्यः तत् एकं गृहमेव निर्माति, पञ्जरमेव निर्माति। तत्तु अचेतनमेव। चेतनात् अचेतनोत्पत्तिः नास्ति वा? अस्त्येव खलु। चेतनादपि अचेतनोत्पत्तिरस्ति, अचेतनादपि चेतनोत्पत्तिर्वर्तते। सर्वथा लोके दृश्यते एव। गोमयात् वृश्चिकोपजनिः, चेतनात् ऊर्णनाभेः
अचेतनस्य तन्तोः उत्पत्तिः अस्त्येव खलु। तत्रापि ऊर्णनाभिः तत्कृते साधारणम् असाधारणमेव कारणं तत् तच्छरीरगतेभ्यः एव स्रवद् वस्तुभ्यः एव तत् तन्तुरूपं जालविशेषादिकं समुत्पन्नं भवति। तदपि व्यवस्थितरीत्या जालनिर्माणमपि तस्मात् भवति। तत्सर्वं भवति चेत् कथं वा नोच्यते नेत्युच्यते इति न च वाच्यं। क्यों नैतदेवं यतः तत्रापि अचेतनांशे एव कार्यकारणभावः। तत्रापि अचेतनांशे एव कार्यकारणभावः। अचेतनात् गोमयात् वृश्चिको जायते इति चेत् तत्र अचेतन गोमये योऽयं चेतनांशः वर्तते तस्मादेव वृश्चिकोत्पत्तिः भवति। एवं अचेतनात् ब्रह्मतत्वात् चेतनात् ब्रह्मतत्वात् अचेतनस्य नखदन्तादीनाम् उत्पत्तिः इति चेत् ब्रह्मणि विद्यमान अचेतनांशो योऽस्ति तस्मादेव अचेतनानाम् उत्पत्तिः। न केवलं तावदेव अत्रापि ऊर्णनाभिः अस्ति खलु। ऊर्णनाभिः यदस्ति तस्मात् कस्य उत्पत्तिर्भवति? जालविशेषस्य उत्पत्तिर्भवति। ऊर्णनाभौ विद्यमानः यः अचेतनांशः शरीररूपेण वर्तते तस्मादेव खलु उत्पत्तिर्भवति। एवं एतस्मिन् शरीरे विद्यमान अचेतनांशः यो वर्तते अस्ति मांस रुधिरम् इत्यादिकं तस्मादेव अचेतनात् अस्य नखविशेषस्य अचेतनस्य उत्पत्तिः केशविशेषस्य अचेतनस्य उत्पत्तिः। तत्रापि चैतन्यांशः सूक्ष्मरूपेण वर्तते इत्यपि साधयितुं शक्यते। सत्त्वादेव हेतोः वृद्ध्यादिकं भवति। कर्तिते सत्यपि वर्धितं भवति। कर्तिते केशे अपि बहुदिनपर्यन्तं सत्त्वं भवति। अतः तत्र चैतन्यांशस्य सत्त्वम् आहोस्मित् अचेतनांशादेव अचेतनस्य तस्य उत्पत्तिः इत्यादिकं च उपपादयितुं शक्यते एव। अतः अचेतनात् चेतनोत्पत्त्यादिकं लोके वर्तते खलु इति उपादाय उपपादनादिकं न कर्तव्यम्। ब्रह्मतत्त्वात् जगदुत्पत्तिः इति चेत् चेतनात् महाचेतनात् हेयप्रत्यनीकात् समस्तकल्याणगुणाकरात् भवदुक्तात् ब्रह्मतत्त्वात् जगतः उत्पत्तिः इति चेत् अचेतनमयस्य अस्य जगतः उत्पत्तिः इति चेत् सालक्षण्यं कथमपि न सम्भवति। अतः ब्रह्मकारणत्ववादः कथमपि वेदान्तिभिः उक्तरीत्या उपपादयितुं न शक्यते एव इति पूर्वपक्षिणाम् आशयः। अतः स्यात् अचेतनत्वेन अभिमतानामपि चैतन्ययोगः श्रुतिषु श्राव्यते। अस्ति खलु अचेतनेपि चैतन्ययोगः अस्ति। तत् श्रुतिरेव वक्ति। तं पृथिव्यब्रवीत् तं पृथिवी अब्रवीत्। पृथिवी तु अचेतनं तत् अब्रवीत् इत्येतत् वक्ति इत्यर्थः। तर्हि तत्र चैतन्यांशः अस्ति चेदेव खलु तद् वक्तुं शक्नोति। पृथिवी अब्रवीत् इति वक्ति। आपो वा अकामयन्त इति वदति। आपः इच्छामकुरुता इत्यर्थः। आपः ऐक्षन्ता इत्यपि अस्ति। इच्छाम् अकुर्वन्ता इत्यर्थः।
इच्छां करोति इति चेत् कामयते इति चेत् कामना इच्छा सा शक्तिः चैतन्यस्यैव सम्भवति, अचैतन्यस्य अचेतनस्य न, चेतनस्यैव सम्भवति। अतः अचेतनेषु पृथिवी जलादिष्वपि चैतन्यांशः वर्तते इति श्रुत्या एव उपपादितम्। अतः चैतन्यांशः अस्त्येव अचेतनेष्वपि पृथिव्यपादिषु। तर्हि चेतनात् परपरपरमपुरुषात् परं ब्रह्मतत्त्वात् जगत् जायते, नाम चेतनमयमेव जगत् जायते इत्यर्थः। तत्र अनुद्भूतं तावदेव अस्त्येव खलु, अन्यथा अब्रवीत् इति न वक्तुं शक्यते, अकामयता इत्येवं रूपेण वक्तुं न शक्यते। उक्तत्वात् चैतन्यांशस्थितिः अस्त्येव। ते हे मे प्राणा अहं श्रेयसे विवदमानाः ब्रह्माणं जग्मुः पश्यत्। केवलं ज्ञानेन्द्रियं न, कर्मेन्द्रियवृत्तित्वमपि तत्कृतप्रवृत्तिरपि अस्ति। ब्रह्माणं जग्मुः, चतुर्मुख ब्रह्म, तत्समीपं जग्मुः, गमुधातुः, गमन गतौ ब्रह्म चतुर्मुख ब्रह्माणम् अभिमुखीकृत्य अगच्छन् इत्यर्थः। के इमे प्राणाः, किमिति इमे प्राणाः इति प्राणशब्दः इन्द्रियवाचकः। इमे प्राणाः नाम इमानि इन्द्रियाणि कानि? चक्षुस्त्वक्श्रोत्रघ्राणरूपाणि विवदमानाः जग्मुः। विवादः, कोऽयं विवादः? अहं श्रेयान् इत्येतस्मिन् विषये विवादः। अहं चक्षुः, अहमेव श्रेयान्, अहं न पश्यामि चेत् भवत्कृते किं कार्यं भवति? अहं न शृणोमि चेत् भवद्भिः किं कर्तुं शक्यते? सः आह्वयति, अहं न शृणोमि चेत् भवान् गन्तुं वा कथं पारयति? अतः अहमेव श्रेयान् इति वक्ति श्रोत्रेन्द्रियम्, अहमेव श्रेयान् इति वक्ति त्वगिन्द्रियम्। अहम् आच्छाद्य न वर्ते तर्हि भवन्तः स्थातुमेव नार्हन्ति। त्वगिन्द्रियं पूर्णरूपेण आवृत्य वर्तते, अत एव खलु इदं शरीरं शरीररूपेण वर्तते। अन्यथा झटित्येव चर्म नास्ति इति चिन्तयन्तु, दिनद्वयाभ्यन्तरे एकदिनाभ्यन्तरे इन्फेक्षन् भवति, मृतं भवति इदं शरीरं। शरीरमेव नष्टं चेत् इन्द्रियस्य किं कार्यम्? अतः अहमेव श्रेयान् इत्येवं रूपेण स्वगिन्द्रियं वक्ति। एवम् अहगुं श्रेयसे इमानि पञ्च इन्द्रियाणि मनसा सह षडिन्द्रियाणि वाक्पाणिपादेभ्यः सह एकादश इन्द्रियाणि सर्वेपि विवदमानाः, विवादं कुर्वाणाः किमकुर्वन्? ब्रह्माणं जग्मुः चतुर्मुख ब्रह्म समीपम् अगच्छन्। वो भवानेव खलु अस्माकं स्रष्टा, अस्मासु कः श्रेष्ठः? तर्हि विवादः एव अभवत् चेत् एतेषां मध्ये, तर्हि एते किम् अचेतनाः? प्राणाः इन्द्रियाणि चेतनान्येव खलु, अचेतनमिति कथमुच्यते? एतादृश इन्द्रियादिसहितं तस्य आश्रयस्थानरूपेण विद्यमानम् इदं शरीरं तैरेव सञ्चाल्यमानं भवति। अतः इदं शरीरमपि अचेतनं न भवितुमर्हति, सचेतनमेव इदमपि शरीरम्। अतः जगत् जायते इति चेत् सर्वं सलक्षणमेव जायते, विलक्षणं नास्ति। अतः न वैलक्षण्यम् इति चेत् उत्तरं पठति इत्येवं रूपेण पुनः आक्षेपे सति उत्तरं पठति। किमिति? अभिमानिव्यपदेशस्तु विशेषानुगतिभ्याम्। पृथिवी ऐक्षत, आपः ऐक्षन्त, अहगुं श्रेयसि विवदमानाः ब्रह्माणं जग्मुः
के इति चेत् प्राणाः न प्राणानाम् अभिमानी देवताः जन्म कामयमानः अभवत् इति चेत् आपः कामयमानः बाणाः नाभूवन् अभिमानी देवताः कामयमानाः अभवन् पृथिवी अब्रवीत् चेत् पृथिवी नाब्रवीत् पृथिवी तु अचेतनं पृथिवी अभिमानी देवता अब्रवीत् इत्यर्थः अतः अब्रवीदिति पृथिवी वचनं वाग्व्यवहारमकरोत् इति नार्थः पृथिवी अभिमानी देवता वाग्व्यवहारमकरोत् इत्यर्थः अतः पृथिव्यब्रवीदिति व्यपदेशः आपः अकामयन्ता इति व्यपदेशः एवमेव प्राणाः अहं श्रेयसे विवदमानाः इत्येवं रूपेण उपपादनादिकं यद्वर्तते तत्सर्वम् अभिमानिव्यपदेशः अयं व्यपदेशः तद्व्यपदेशो नास्ति अपि तु तदभिमानिव्यपदेशः तदभिमानी देवताः अहगुं श्रेयसि व्यूदिरे इत्यर्थः अतः जगदब्रवीत् पृथिवी अब्रवीत् इत्येवं रूपेण अङ्गीकृत्य तत्र चैतन्यांशो वर्तते इति वक्तव्यं नास्ति इति चेत् उत्तरं पठति अभिमानिव्यपदेशस्तु विशेषानुगतिभ्याम् अयन्तु अभिमानिव्यपदेशः तु शब्दः पक्षव्यावर्तकः पूर्वं यदुक्तं तस्य व्यावर्तिः क्रियते किं चोदित आशङ्कानिवृत्त्यर्थः का आशङ्का कृता पृथिवी वक्ति खलु अतः तत्र चैतन्यांशो अस्ति इति उक्तं खलु तत्र तन्निरासः क्रियते न तत्र चैतन्यांशो अस्ति पृथिव्यां चैतन्य पूर्वपक्षिणाम् एव उपपादनं न तत्र चैतन्यांशो अस्ति तदभिमानी देवतासु एव चैतन्यांशः देवतास्तु चेतनाः यथा मनुजाः चेतनाः तथा अतः तदभिमानी व्यपदेशः एव कुतः विशेष अनुगतिभ्याम् तं पृथिवी अब्रवीत् इत्यादिषु पृथिव्यादिशब्दैः किं व्यपदिश्यते इति चेत् अभिमानिव्यपदेशः क्रियते कुतः विशेषानुगतिभ्यां विशेषः विशेषणं देवताशब्देन विशेष्य पृथिव्यादयः अभिधीयन्ते देवता इति चेत् देवता पृथिवी इति चेत् पृथिव्यभिमानी देवताः एव तत्र विशेषरूपेण भवन्ति कुतः ताः अब्रवीत् ताः सा अब्रवीत् का सा पृथिवी अभिमानी शब्द का अर्थ क्या है अभिमानी इत्येतत् तस्य अभिमानी देवता तम् आश्रित्य विद्यमान देवता अस्य शरीरस्य अभिमानी कः अहं चेतनः एवं अस्य गृहस्य अभिमानी देवता कः वास्तुपुरुषः क्षेत्रस्य अभिमानी देवता कः क्षेत्रपालः क्षेत्रम् अब्रवीत् इति चेत् कोऽर्थः क्षेत्रपालः अब्रवीत् इत्यर्थः नाम क्षेत्राभिमानी देवता अब्रवीत् इत्यर्थः अतः सर्वत्रापि अभिमानी देवताः वर्तन्ते चेत् चक्षुः अब्रवीत् चेत् चक्षुरभिमानी देवता अब्रवीत् इत्यर्थः चक्षुः तु न वक्तुं शक्नोति यतोहि अचेतनं तत् अतः इत्यर्थः देवताशब्देन विशेष्य देवताशब्देन विशेष्य पृथिव्यादयः अभिधीयन्ते केवलं तत्र पृथिवी नोच्यते देवता विशेषिता पृथिवी एव उच्यते देवता विशेषितः घटः एव उच्यते घटः जलं कामयते
अतः जलं पूरय इति चेत् घटः किं जलं कामयते वा न घटाभिमानी देवता जलं कामयते इत्यर्थः कुतः विशेष अनुगतिभ्यामिति हन्ताहमिमास्तिस्रो देवताः इति तेजोबन्नानि देवताशब्देन विशेष्यन्ते हन्ताः तत्र स्पष्टरूपेण श्रुतिवाक्यमेव तत्र प्रमाणम् अभिमानी देवताः एव इति कथमुच्यते भवता इति चेत् श्रुतिरेव वक्ति हन्ताहमिमास्तिस्रो देवताः इमाः तिस्रः देवताः त्रयाणां कृते केषां पृथिव्यप् तेजसां कृते तिस्रो देवताः पृथिव्यभिमानी देवता अबभिमानी देवता तेजोभिमानी देवता इति उपलक्षणविधया वायुअभिमानी देवता आकाशाभिमानी देवता अपि आकाशवायुवः उच्यते एवमेव गृहस्य कृते गृहाभिमानी देवता क्षेत्रस्य कृते क्षेत्राभिमानी देवता ग्रामस्य कृते ग्रामाभिमानी देवता भवत्येव खलु लोकेऽपि व्यवहारे अस्ति अतः हन्ताहमिमास्तिस्रो देवताः इत्येवं रूपेण तासु त्रिषु तिस्रः देवताः उक्ताः पृथिव्यभिमानी जलाभिमानी तेजोभिमानी इति त्रिषु उक्तत्वात् पञ्चसोऽपि देवताः एव उपलक्षणविधया त्रिषु उक्तत्वात् तदाधारेणैव पञ्चसोऽपि वक्तुं शक्यते पञ्चसु उक्तत्वादेव हेतोः पाञ्चभौतिकेषु पदार्थेष्वपि देवताः भवन्ति अभिमानिनः भवन्ति यथा पाञ्चभौतिके देहे अहमभिमानी पाञ्चभौतिके देहे त्वं तत्र अभिमानी अतः अभिमानी देवताः इत्येवं रूपेण उच्यते नाम अभिमानी जीवाः इत्यर्थः तत्र अभिमानी देवताः अत्र अभिमानी मनुजाः देवतिर्यं मनुष्यस्थावररूपेण विद्यमानत्वात् अभिमानी जन्तुः कुत्रचित् ते देवाः प्राणे निःश्रेयसं विदित्वा इति च ते देवाः प्राणे निःश्रेयसं विदित्वा अनुगतिः अनुप्रवेशः अग्निर्वाग्भूत्वा मुखं प्राविशत् आदित्यश्चक्षुर्भूत्वा क्षिणी प्राविशत् वायुः प्राणो भूत्वा नासिके प्राविशत् स्पष्टं वाक्यं पृथिव्यां कः अभिमानी देवता का अभिमानी देवता चक्षुषि का अभिमानी देवता तदपि वक्ति पश्यन्तु ते देवाः प्राणे निःश्रेयसं विदित्वा प्राणेष्वेव निःश्रेयसं जानन्ति नाम यावत्पर्यन्तं प्राणः भवति तावत्पर्यन्तमेव अत्र अनन्तरमेव निःश्रेयसः मार्गः श्रेयो मार्गः इति विदित्वा किं वदन्ति अग्निर्वा पश्यन्तु अग्निः एव वाग्भूत्वा मुखं प्राविशत् अग्निः मुखं मुखरूपमिन्द्रियं प्राविशत् आदित्यः चक्षुः प्राविशत् चक्षुषं प्राविशत् चक्षुः प्राविशत् वायुः प्राणो भूत्वा मुखं प्राविशत् तदपि नासिके प्राविशत् प्राणो भूत्वा कः वायुदेवता अत्र वायुः अभिमानी देवता अत्र आदित्यः अभिमानी देवता चक्षुषि वाक्सु नाम वागिन्द्रिये कः अभिमानी देवता अग्निः इति तत्र अभिमानी व्यपदेशः उक्तः एव वागाद्यभिमानित्वेन अग्न्यादीनाम् अनुप्रवेशः अपि श्रूयते अतः ताः एव अभिमानी देवताः पृथिवी अब्रवीत् चेत् पृथिव्यभिमानी देवता अब्रवीत् आपः अब्रवीत् चेत् जलाभिमानी देवता वरुणः अब्रवीत् इत्यर्थः वरुणस्तु चेतनः वक्तुं शक्नोति
वागाद्यभिमानि देवताः अतः जगतः अचेतनत्वेन विलक्षणत्वात् ब्रह्मकार्यत्व अनुपपत्तेः। जगत् पश्यतु अचेतनम्, अतः तत् ब्रह्मकार्यं न भवितुमर्हति। पृथिवीम् असृजते इति चेत् पृथिव्यभिमानि देवताम् असृजते इत्यर्थो वा? सः तु चेतनः नित्यः। पृथिवीम् असृजते इति चेत् पृथिवीं भौतिकीम् असृजते इत्यर्थः। तस्य सृष्टिस्तु परमपुरुषात् परब्रह्मतत्त्वात् न भवितुमर्हति। यतोहि सः अचेतनः, जगत्तु अचेतनम्। अतः तत्कार्यत्व अनुपपत्तेः तर्कानुगृहीतस्मृत्यनुरोधेन जगतः प्रधानोपादानत्वं वेदान्तैः प्रतिपाद्यते। अतः स्मृत्यनुगुणत्वेन रूपेणैव वेदान्तैः जगतः कारणत्वम् उच्यते, नाम प्रकृतिकारणत्वमेव उच्यते। स्मृत्यनुरोधेन जगतः प्रधानोपादानत्वं, ब्रह्मोपादानत्वं न, जगतः प्रधानोपादानत्वमेव वेदान्तैः प्रतिपाद्यते, न तु ब्रह्मकारणत्वं प्रतिपाद्यते। इत्येवं रूपेण पुनः पूर्वपक्षे प्राप्ते इति प्राप्ते अभिधीयते। किमिति? दृश्यते तु शब्दः पक्षव्यावर्तकः, सः न सम्भवति। कुतः? दृश्यते, यतोहि दृश्यते, दर्शन हो रहा है ना, इसलिए। तत्कथमिति अग्रिमे वर्गे आलोकयामः।